ओम नमो भगवते वासुदेवाय। श्रीमद्भागवत महापुराणं पंचमः स्कन्धः अथ प्रथमोऽध्यायः। राजोवाच प्रियव्रतो भागवत आत्मा रामः कथं मुने गृहे रमत यन्मूलः कर्मबन्धः पराभवः न नूनं मुक्तसङ्गानां तादृशानां द्विजर्षभ गृहेष्वभिनिवेशोऽयं पुंसां भवितुमर्हति महतां खलु विप्रर्षे उत्तमश्लोकपादयोः छाया निर्वृतचित्तानां न कुटुम्बे स्पृहामतिः संशयोऽयं महान् ब्रह्मन्दारागारसुतादिषु सक्तस्य यत् सिद्धिरभूत् कृष्णे च मतिरच्युता। श्री शुक उवाच बाढमुक्तं भगवत उत्तमश्लोकस्य श्रीमच्चरणारविन्दमकरन्दरस आवेशितचेतसो भागवत परमहंसदयितकथां किञ्चिदन्तराय विहतां स्वां शिवतमां पदवीं न प्रायेण हिन्वन्ति। यर्हि वावह राजन् स राजपुत्रः प्रियव्रतः परमभागवतो नारदस्य चरणोपसेवया अंजसा अवगत परमार्थसतत्वो ब्रह्मसत्रेण दीक्षिष्यमाणो अवनितलपरिपालनायाम्नात प्रवरगुणगणैकान्तभाजनतया स्वपित्रोपामन्त्रितो भगवति वासुदेव एवा व्यवधानसमाधियोगेन समावेशितसकलकारकक्रियाकलापो नैवाभ्यनन्दत् यद्यपि तदप्रत्याम्नातव्यं तदधिकरण आत्मनो अन्यस्मादसतोऽपि पराभवम् अन्वीक्ष्यमाणः। अतः भगवान् आदिदेव एतस्य गुणविसर्गस्य परिबृंहणानुध्यानव्यवसितसकलजगदभिप्राय आत्मयोनिरखिलनिगमनिजगणपरिवेष्टितः स्वभवनादवततार। स तत्र तत्र गगनतल उडुपतिरिव विमानावलिभिरनुपथममरपरिवृढैरभिपूज्यमानः पथि पथि च वरूथशः सिद्धगन्धर्वसाध्यचारणमुनिगणैरुपगीयमानो गन्धमादनद्रोणिमवभासयन्नुपससर्प। तत्र ह वा एनं देवर्षिर्हंसयानेन पितरं भगवन्तं हिरण्यगर्भम् उपलभमानः सहसैवोत्थायार्हणेन सह पितापुत्राभ्याम् अवहिताञ्जलिरुपतस्थे। भगवानपि भारत तदुपनीतार्हणः सूक्तवाक्येनातितरा मुदितगुणगणावतारसुजयः प्रियव्रतमादिपुरुषस्तं सदयः सावलोक इति होवाच। श्रीभगवानुवाच निबोधता तेदमृतं ब्रवीमि मा सूयितुं देवमर्हस्य प्रमेयम् वयं भवस्ते तत एष महर्षिर्वहाम सर्वे विवशायस्य दिष्टम् न तस्य कश्चित् तपसा विद्यया वा न योगवीर्येण मनीषया वा नैवार्थधर्मैः परतस्वतो वा कृतं विहन्तुं तनुभृद्विभूयात् भवाय नाशाय च कर्म कर्तुं शोकाय मोहाय सदा भयाय सुखाय दुःखाय च देहयोगमव्यक्तदिष्टं जनताङ्गधत्ते यद्वाचितन्त्यां गुणकर्मदामभिः सुदुस्तरैर्वत्स वयं सुयोजिताः सर्वे वहामो बलिमीश्वराय प्रोतानसीव द्विपदे चतुष्पदः ईशाभिसृष्टं ह्यवरुन्ध्महेङ्ग दुःखं सुखं वा गुणकर्मसङ्गात् आस्थाय तत्तद्यदयुङ्क्तनाथश्चक्षुष्मतान्धा इव नीयमानाः मुक्तोऽपि तावद्बिभ्रूयात् स्वदेहमारब्धमश्नन्नभिमानशून्यः यथानुभूतं प्रतियातनिद्रः किं त्वन्यदेहाय गुणान्न वृङ्क्ते भयं प्रमत्तस्य वनेष्वपि स्याद् यतः स आस्ते सह षट्सपत्नः जितेन्द्रियस्यात्मरतेर्बुधस्य गृहाश्रमः किं नु करोत्यवद्यम् यः षट्सपत्नान् विजिगीषमाणो गृहेषु निर्विश्य यतेत पूर्वम् अत्येति दुर्गाश्रित ऊर्जितारीन् क्षीणेषु कामं विचरेद्विपश्चित् त्वं त्वब्जनाभाङ्घ्रिसरोजकोश दुर्गाश्रितो निर्जितषट्सपत्नः भुङ्क्ष्वेह भोगान् पुरुषातिदिष्टान् विमुक्तसङ्गः प्रकृतिं भजस्व। श्रीशुक उवाच इति समभिहितो महाभागवतो भगवतस्त्रिभुवनगुरोरनुशासनमात्मनो लघुतया अवनतशिरोधरो बाढमिति स बहुमानमुवाह। भगवानपि मनुना यथावदुपकल्पितापचितिः प्रियव्रतनारदयो रविशममभिसमीक्षमाणयोरात्मसमवस्थानमवाङ्मनसं
क्षयम् अव्यवहृतं प्रवर्तयन्नगमत्। मनुरपि परेणैवं प्रतिसन्धितमनोरथः सुरर्षिवरानुमतेनात्मजमखिलधरामण्डलस्थितिगुप्तय आस्थाप्य स्वयम् अतिविषमविषयविषजलाशयाशाया उपरराम। इति हवावस जगतीपतिरीश्वरेच्छयाधिनिवेशितकर्माधिकारो अखिलजगद्बन्धध्वंसनपरानुभावस्य भगवत आदिपुरुषस्याङ्घ्रियुगलानवरतध्यानानुभावेन परिरन्धितकषायाशयो अवदातोऽपि मानवर्धनो महतां महीतलमनुशशास। अथ च दुहितरं प्रजापतेर्विश्वकर्मण उपयेमे बर्हिष्मतिं नाम। तस्यामुहवाव आत्मजान् आत्मसमानशीलगुणकर्मरूपवीर्योदारान् 10 भावयां बभूव। कन्यां च यवीयसीम् ऊर्जस्वतीं नाम। आग्निध्रेध्मजिह्वयज्ञबाहु महावीर हिरण्यरेतो घृतपृष्ठ सवन मेधातिथि वीतिहोत्र कवय इति सर्व एव अग्निनामानः। एतेषां कविर्महावीरः सवन इति 3 आसन् ऊर्ध्वरेतसस्। त आत्मविद्यायाम् अर्भभावादारभ्य कृतपरिचयाः पारमहंस्यमेवाश्रमम् अभजन्। तस्मिन्नु हवा उपशमशीलाः परमर्षयः सकलजीवनिकायावासस्य भगवतो वासुदेवस्य भीतानां शरणभूतस्य श्रीमच्चरणारविन्दाविरतस्मरणा विगलितपरमभक्तियोगानुभावेन परिभावितान्तर्हृदयाधिगते भगवति सर्वेषां भूतानाम् आत्मभूते प्रत्यगात्मन्येवात्मनस्तादात्म्यम् अविशेषेण समीयुः। अन्यस्यामपि जायायां 3 पुत्रा आसन्। उत्तमस्तामसो रैवत इति मन्वन्तराधिपतयः। एवमुपशमायनेषु स्वतनयेष्वथ जगतीपतिर्जगतिम् अर्बुदान्येकादश परिवत्सराणाम् अव्याहताखिलपुरुषकारसारसंभृतदुर्दण्डयुगलापीडितमौर्विगुणस्तनितविरमितधर्मप्रतिपक्षो बर्हिष्मत्याश्चानुदिनमेधमानप्रमोदप्रसरण यौषिण्यव्रीडाप्रमुषितहासावलोकरुचिरक्ष्वेल्यादिभिः पराभूयमान विवेक इव अनवबुध्यमान इव महामना बुभुजे। यावदवभासयति सुरगिरिमनुपरिक्रामन् भगवान् आदित्यो वसुधातलम् अर्धेनैव प्रतपति अर्धेन अवच्छादयति तदा हि भगवदुपासनोपचिताति पुरुषप्रभावस्तद् अनभिनन्दन् समझवेन रथेन ज्योतिर्मयेन रजनीमपि दिनं करिष्यामि इति सप्तकृत्वस्तरणिमनुपर्यक्रामत् द्वितीय इव पतङ्गः। ये वा ऊह तद्रथचरणनेमिकृतपरिखातास्ते 7 सिन्धव आसन् यत एव कृताः 7 भुवो द्वीपाः। जम्बू प्लक्ष शाल्मली कुश क्रौञ्च शाकपुष्करसंज्ञास्तेषां परिमाणं पूर्वस्माद् उत्तर उत्तरो यथासङ्ख्यं द्विगुणमानेन बहिः समन्तत उपकृप्ताः। क्षारोदेक्षुरसोद सुरोद घृतोद क्षीरोद दधिमण्डोद शुद्धोदाः 7 जलधयः 7 द्वीपपरिखा इवाभ्यन्तरद्वीपसमाना एकैकस्येन यथानुपूर्वं 7 बहिर्द्वीपेषु पृथक् परित उपकल्पितास्तेषु जम्वादिषु बर्हिष्मतिपतिरनुव्रतानात्मजान् आग्निध्रेध्मजिह्वयज्ञबाहु हिरण्यरेतो घृतपृष्ठमेधातिथि वीतिहोत्रसंज्ञान् यथासङ्ख्येनैकैकस्मिन्नेकमेवाधिपतिं विदधे। दुहितरं चोर्जस्वतीं नामोशनसे प्रायच्छद् यस्यामासीत् देवयानी नाम काव्यसुता। नैवं विदः पुरुषकार उरुक्रमस्य पुंसां तदङ्घ्रिरजसा जितषद्गुणानां चित्रं विदूर विगतः सकृदाददीत यन्नामधेयमधुना स जहाति बन्धम्। स एवम् अपरिमितबलपराक्रम एकदा तु देवर्षिचरणानुशयनानुपतितगुणविसर्गसंसर्गेण निर्वृतमिवात्मानं मन्यमान आत्मनिर्वेद इदमाह। अहो असाध्वनुष्ठितं यदभिनिवेशितोऽहम् इन्द्रियैरविद्यारचितविषमविषयान्धकूपे तदलमलममुष्या विनोदमृगं मां धिग्धिगिति गर्हयाञ्चकार। परदेवताप्रसादाधिगतात्मप्रत्यवमर्शेनानुप्रवृत्तेभ्यः पुत्रेभ्य इमां यथादायं विभज्य भुक्तभोगां च महिषीं मृतकमिव सह महाविभूतिमपहाय स्वयं निहितनिर्वेदो हृदि गृहीत हरिविहारानुभावो भगवतो नारदस्य पदवीं पुनरेवानुससार। तस्य हवा एते श्लोकाः। प्रियव्रतकृतं कर्म को नु कुर्याद् विनेश्वरं यो नेमिनिम्नैरकरोच्छायां घ्नन् भूसंस्थानं कृतं येन सरिद्गिरिवनादिभिः
सीमा च भूतनिर्वृत्त्यै द्वीपे द्वीपे विभागशः भौमं दिव्यं मानुषं च महित्वं कर्मयोगजम् यश्चक्रे निरयौपम्यं पुरुषानुजनप्रियः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पञ्चमस्कन्धे प्रियव्रतविजये प्रथमोऽध्यायः।